श्रीसङ्कष्टनाशन विष्णुस्तोत्रम्। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा। नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा। नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा। नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदा शङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा। नमो दैत्यसन्ता पिता मृत्युदुःखा
चलध्वंसदं भूलये विष्णवे ते भुजंगे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्म। नमो दैत्यसन्ता पितामृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजंगे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्म। नमो दैत्यसन्ता पितामृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजंगे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्म। नमो दैत्यसन्ता पितामृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजंगे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु
रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापाककर्त्रे विकर्त्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पितामृत्यदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे
विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यथा यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यथा यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यथा यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच सङ्कष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् सङ्कटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यथा यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच
संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै नतास्मो नतास्मा नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते भुजङ्गे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै नतास्मो नतास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस् स्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाया सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै
न तास्मो न तास्मा। नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते। भुजंगे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै न तास्मो न तास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै न तास्मो न तास्मा। नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते। भुजंगे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै न तास्मो न तास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। नारद उवाच पुनर्दैत्यं समायान्तं दृष्ट्वा देवाः सवासवः भयप्रकम्पिताः सर्वे विष्णुं स्तोतुं प्रचक्रमुः। देवाऊचुः नमो मत्स्यकूर्मादि नानास्वरूपः सदा भक्तिकार्यो यता यात्रिहन्त्रे विधात्रादिसर्गस्थितिध्वंसकर्त्रे गदाशङ्खपद्मा रिहस्तायतेस्तु रमावल्लभाय सुराणां निहन्त्रे भुजङ्गारियानाय पीताम्बराय मखादिक्रियापा ककत्रे विकत्रे शरण्याय तस्मै न तास्मो न तास्मा। नमो दैत्यसन्ता पिता मृत्युदुःखा चलध्वंसदं भूलये विष्णवे ते। भुजंगे सतल्पे शयानाक्रचन्द्र दिनेत्राय तस्मै न तास्मो न तास्म। नारद उवाच संकष्टनाशनं नाम स्तोत्रमेतत् पठेन्नरः स कदाचित् संकटः पीड्यते कृपया हरेः। इति श्री पद्मपुराणे पृथुनारद संवादे संकटनाशन विष्णुस्तोत्रम् सम्पूर्णम्।